उद्यमेनैव सिद्ध्यन्ति कार्याणि न मनोरथैः न हि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगाः। अर्थात कोऽपि विजयं प्राप्तुम् इच्छति चेत् तेन अवश्यं कठिनप्रयत्नं करणीयम्। केवलम् इच्छया विजयं न प्राप्यते, प्रयत्नेन एव कार्याणि सिद्ध्यन्ति, मनोरथैः न। अतः अस्माभिः प्रयत्नेन कार्याणि करणीयानि, तेन फलप्राप्तिः अपि भवति। सिंहः वनराजः इति कथ्यते, सोऽपि प्रयत्नं कृत्वा एव मृगान् गृह्णाति। सुप्तस्य सिंहस्य मुखे मृगाः स्वयमेव न प्रविशन्ति।